ध्यानम्। केषाञ्चित् प्रेम पुंसां विगलितमनसां बाललीलाविलासं, केषां गोपाललीलाङ्कितरसिकतनुर्वेणुवाद्येन देवं, केषां वामा समाजे जनितमनसि जो दैत्यदर्पापहैवं, ज्ञात्वा भिन्नाभिलाषं स जयित जगताम् ईश्वरस्तादृशोऽभूत्। क्षीराब्धौ कृतसंस्तवः सुरगणैर्ब्रह्मादिभिः पण्डितैः प्रोद्भूतो वसुदेव सद्मनि मुदा चिक्रीडयो गोकुले। कंसध्वंसकृते जगाम मधुरां साराम सद्वारकां, गोपालोऽखिल गोपिका जनसखः पायादपायात्सनः। फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं, श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं, गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं, गोविन्दं कलवेणुवादनरतं दिव्याङ्गभूषं भजे। ॐ कृष्णश्रीवल्लभः शार्ङ्गी विश्वक्सेनः स्वसिद्धिदः, क्षीरोदधामा व्यूहेशः शेषशायी जगन्मयः, भक्तिगम्यत्रयिर्मूर्तिर्भारार्तवसुधास्तुतः, देवदेवो दया सिन्धुर्देवदेवे शिखामणिः, सुखभावः सुखाधारो मुकुन्दो मुदिताशयः, अविक्रियक्रियामूर्तिरध्यात्मा स्वस्वरूपवान्, शिष्टाभिलक्ष्यो भूतात्मा धर्मत्राणार्थचेष्टितः, अन्तर्यामी कलारूपः कालावयवसाक्षिकः, वसुधाया सहरणो नारदप्रेरणोन्मुखः, प्रभूष्णुर्नारदोद्गीतो लोकरक्षापरायणः, रौहिणेयकृतानन्दो योगज्ञाननियोजकः, महागुहान्तर्निक्षिप्तः पुराणवपुरात्मवान्, शूरवंशैकधीशौरिः कंसशङ्काविषादकृत्, वसुदेवोल्लसच्छक्तिर्देवक्यष्टमगर्भगः, वसुदेवसुतः श्रीमान् देवकीनन्दनो हरिः, आश्चर्यबालश्रीवत्सलक्ष्मवक्षाश्चतुर्भुजः, स्वभावोत्कृष्टसद्भावः कृष्णाष्टम्यन्तसम्भवः, प्राजापत्यर्क्षसम्भूतो निशीथसमयोदितः, शङ्खचक्रगदा पद्मपाणिः पद्मनिभेक्षणः, किरीटी कौस्तुभोरस्कः स्फुरन्मकरकुण्डलः, पीतवासा घनश्यामः कुञ्चिताञ्चितकुन्तलः, सुव्यक्तव्यक्ताभरणः सूतिकाग्रहभूषणः, कारागारान्धकारघ्नः पितृप्राग्जन्मसूचकः, वसुदेवस्तुतस्तोत्रं तापत्रयनिवारणः, निरवद्यक्रियामूर्तिर्न्यायवाक्यनियोजकः, अदृष्टचेष्टः कूटस्थो धृतलौकिकविग्रहः, महर्षि मानसोल्लासो महिमङ्गलदायकः, सन्तोषितसुरव्रातः साधुचित्तप्रसादकः, जनकोपायनिर्देष्टा देवकीनयनोत्सवः, पितृपाणिपरिष्कारो मोहितागाररक्षकः, स्वशक्त्युद्धाटिताशेषः कपाटः पितृवाहकः, शेषोरगफणाच्छत्रः शेषोक्ताख्यासहस्रकः, यमुनापूरविध्वंसी स्वभासोद्भासितव्रजः, कृतात्मविद्याविन्यासो योगमायाग्रसम्भवः, दुर्गानिवेदितोद्भावो यशोदातल्पशायकः, नन्दगोपोत्सवस्फूर्तिर्व्रजानन्दकरोदयः, सुजातजातकर्मश्रीर्गोपीभद्रोक्तिनिर्वृतः, अलीकनिद्रोपगमः पूतनास्तनपीडनः, स्तन्यात्तपूतना प्राणः पूतनाक्रोशकारकः, विन्यस्तरक्षा गोधूलिर्यशोदाकरलालितः, नन्दाघ्रातशिरोमध्यः सुगतिप्रदः। बालः पर्यङ्कनिद्रालुर्मुखार्पितपदाङ्गुलिः। अञ्जनस्निग्धनयनः पर्यायाङ्कुरितस्मितः। लीलाक्षस्तरलालोकः शकटासुरभञ्जनः। द्विजोदितस्वस्त्ययनो मन्त्रपूतजलाप्लुतः। यशोदोत्सङ्गपर्यङ्को यशोदामुखवीक्षकः। यशोदास्तन्यमुदितस्तृणावर्तादिदुःसहः। तृणावर्तासुरध्वंसी मात्रविस्मयकारकः। प्रशस्तनामकरणो जानुचङ्क्रमणोत्सुकः। व्यालम्बिचूलिकारत्नो घोषगोपप्रहर्षणः। स्वमुखप्रतिबिम्बार्थी ग्रीवा व्याघ्रनखोज्ज्वलः। पङ्कानुलेपरुचिरो मांसलोरूकटीतटः। घृष्टजानुकरद्वन्द्वः प्रतिबिम्बानुकारकृत। अव्यक्तवर्णवाग्वृत्तिः स्मितलक्ष्यरदोद्गमः। धात्रीकरसमालम्बी प्रस्खलच्चित्रचङ्क्रमः। अनुरूपवयस्याढ्यश्चारुकौमारचापलः। वत्सपुच्छसमाकृष्टो वत्सपुच्छविकर्षणः। विस्मारितान्यव्यापारो गोपगोपीमुदावहः। अकालवत्सनिर्मुक्ता व्रजव्याक्रोशसुस्मितः। नवनीतमहाचोरो दारकाहारदायकः। पीठोलूखलसोपानः क्षीरभाण्डविभेदनः। शिक्यभाण्डसमाकर्षी ध्वान्तागारप्रवेशकृत्। भूषारत्नप्रकाशाढ्यो गोप्युपालम्बभर्त्सितः। परागधूसराकारो मृद्भक्षणकृतेक्षणः। बालोक्तमृत्कथारम्भो मित्रान्तर्गूढविग्रहः। कृतसन्त्रासलोलाक्षो जननी प्रत्ययावहः। मातृदृश्यात्तवदनो वक्त्रलक्ष्यचराचरः। यशोदालालितस्वात्मा स्वयं स्वाच्छन्द्यमोहनः। सवित्री स्नेहसंश्लिष्टः सवित्रीस्तनलोलुपः। नवनीतार्थनाप्रह्वो नवनीतमहाशनः। मृषाकोपप्रकम्पोष्ठो गोष्ठाङ्गनविलोकनः। दधिमन्तघटीभेत्ता किङ्किणीक्वणसूचितः। हयङ्गवीनरसिको मृषाश्रुश्चौर्यशङ्कितः। जननीश्रमविज्ञाता दामबन्धनियन्त्रितः। दामाकल्पश्चलापाङ्गो गाढोलूखलबन्धनः। आकृष्टोलूखलोऽनन्तः कुबेरसुतशापवित्। नारदोक्तिपरामर्शी यमलार्जुनभञ्जनः। धनदात्मजसङ्घुष्टो नन्दमोचितबन्धनः। बालकोद्गीतनिरतो बाहुक्षेपोदितप्रियः। आत्मज्ञो मित्रवशगो गोपीगीतगुणोदयः। प्रस्थानशकटारूढो वृन्दावनकृतालयः। गोवत्सपालनैकाग्रो नानाक्रीडापरिच्छदः। क्षेपणीक्षेपणप्रीतो वेणुवाद्यविशारदः। वृषवत्सानुकरणो वृषध्वनिविडम्बनः। नियुद्धलीलासंहृष्टः कूजानुकृतकोकिलः। उपात्तहंसगमनः सर्वजन्तुरुतानुकृत्। भृङ्गानुकारी दध्यन्नच्चोरो वत्सपुरःसरः। बलिबकासुरग्राही बकतालुप्रदाहकः। भीतगोपार्भकाहूतो बकचञ्चुविदारणः। बकासुरारिर्गोपालो बालो बालाद्भुतावहः। बलभद्रसमाश्लिष्टः कृतक्रीडानिलायनः। क्रीडासेतुनिधानज्ञः प्लवङ्गोत्प्लवनोद्भुतः। कन्दुकक्रीडनो लुप्तनन्दादिभववेदनः। सुमनोऽलङ्कृतः शिरः स्वादुस्निग्धान्नशिक्यभृत्। गुञ्जाप्रालम्बनच्छन्नः पिञ्छैरलकवेषकृत्। वन्याशनप्रियः शृङ्गरवाकारितवत्सकः। मनोज्ञपल्लवोत्तंसपुष्पस्वेच्छात्तषट्पदः। मञ्जुषिञ्चितमञ्जीरचरणः करकङ्कणः। अन्योन्यशासनः क्रीडापटुः परमकैतवः। प्रतिध्वानप्रमुदितः शाखाचतुरचङ्क्रमः। अघदानवसंहर्ता व्रजविघ्नविनाशनः। व्रजसञ्जीवनश्रेयो निधिर्दानवमुक्तिदः। कालिन्दीपुलिनासीनः सह भुक्तव्रजार्भकः। कक्षाजठरविन्यस्तवेणुर्वल्लवचेष्टितः। भुजसन्ध्यन्तरन्यस्तशृङ्गवेत्रः शुचिस्मितः। वामपानिस्थदध्यन्नकबलः कलभाषणः। अङ्गुल्यन्तरविन्यस्तफलः परमपावनः। अदृश्यतर्णकान्वेषी वल्लवार्भकभीतिहा। अदृष्टवत्सपव्रातो ब्रह्मविज्ञातवैभवः। गोवत्सवत्सपान्वेषी विराट्पुरुषविग्रहः। स्वसङ्कल्पानुरूपार्थो वत्सवत्सपरूपधृक्। यथा वत्सक्रियारूपो यथा स्थाननिवेशनः। यथा व्रजार्भकाकारो गोगोपीस्तन्यपः सुखी। चिराद्वलोहितो दान्तो ब्रह्मविज्ञातवैभवः। विचित्रशक्तिर्व्यालीनसृष्टगोवत्सवत्सपः। ब्रह्मत्रपाकरो धातृस्तुतः सर्वार्थसाधकः। ब्रह्ममयो व्यक्तस्तेजो रूपः सुखात्मकः। निरुक्तं व्याकृतिर्व्यक्तो निरालम्बनभावनः। प्रभविष्णुरतन्त्रीको देवपक्षार्थरूपधृक्। अकामः सर्ववेदादिरणीयस्थूलरूपवान्। व्यापी व्याप्यः कृपाकर्ता विचित्राचारसम्मतः। छन्दोमयः प्रधानात्मा मूर्ता मूर्तिद्वयाकृतिः। अनेकमूर्तिरक्रोधः परः प्रकृतिरक्रमः। सकलावरणोपेतः सर्वदेवो महेश्वरः। महाप्रभावनः पूर्ववत्सवत्सपदर्शकः। कृष्णयादवगोपालो गोपालोकनहर्षितः। स्मितेक्षा हर्षितब्रह्मा भक्तवत्सलवाक्प्रियः। ब्रह्मानन्दाश्रुधौताङ्घ्रिर्लीला वैचित्र्यकोविदः। बलभद्रैकहृदयो नामाकारितगोकुलः। गोपालबालको भव्यो रज्जुयज्ञोपवीतवान्। वृक्षच्छायाहता शान्तिर्गोपोत्सङ्गोपबर्हणः। गोपसंवाहितपदो गोपव्यजनवीजितः। गोपगानसुखोन्निद्रश्रीदामार्जितसौहृदः। सुनन्दः सुहृदेकात्मा सुबलः प्राणरञ्जनः। तालीवनकृतक्रीडो बलपातितधेनुकः। गोपी सौभाग्यसम्भाव्यो गोधूलिच्छुरितालकः। गोपी विरहसन्तप्तो गोपिकाकृतमज्जनः। प्रलम्बबाहुरुत्फुल्लपुण्डरीकावतंसकः। विलासललितस्मेरगर्भलीलावलोकनः। स्रग्भूषणानुलेपाढ्यो जनन्यूपहृतान्नभुक्। वरशय्याशयो राधा प्रेमसल्लापनिर्वृतः। यमुनातटसञ्चारी विषार्तव्रजहर्षदः। कालियक्रोधजनकः वृद्धा हि कुलवेष्टितः। कालिया हि फनारङ्गनटः कालियमर्दनः। नागपत्नीस्तुतिप्रीतो नानावेषः समृद्धिकृत्। अविष्वक्तदृगात्मेषत्खद्रिगात्मस्तुतिप्रियः। सर्वेश्वरः सर्वगुणः प्रसिद्धः सर्वसात्वतः। अकुण्ठधामा चन्द्रार्कदृष्टिराकाशनिर्मलः। अनिर्देश्य गतिर्नागवनितापतिभैक्षदः। स्वाङ्घ्रिमुद्राङ्कनागेन्द्रमूर्धा कालीयसंस्तुतः। अभयो विश्वतश्चक्षुस्तुतोत्तमगुणः प्रभुः। अहमात्मा मरुत्प्राणः परमात्मा द्युशीर्षवान्। नागोपायनहृष्टात्मा हृदोत्सारितकालियः। बलभद्रसुखालापो गोपालिङ्गननिर्वृतः। दावाग्निभीतगोपाल गोप्ता दावाग्निनाशनः। नयनाच्छादनक्रीडालम्पटो नृपचेष्टितः। काकपक्षधरः सौम्यो बलवाहककेलिमान्। बलघातितदुर्धर्ष प्रलम्बो बलवत्सलः। मुञ्जाटव्यग्निशमनः प्रावृट्कालविनोदवान्। शिलान्यस्तान्नृभृद्दैत्यसंहर्ता शाद्वलासनः। सदाप्तगोपिकोद्गीतः कर्णिकारावतंसकः। नटवेषधरः पद्ममालाङ्को गोपिकावृतः। गोपीमनोहरापाङ्गो वेणुवादनतत्परः। विन्यस्तवदनाम्भोजश्चारुशब्दकृताननः। बिम्बाधरार्पितोदारवेणुर्विश्वविमोहनः। व्रजसंवर्णितश्राव्यवेणुनादश्रुतिप्रियः। गोगोपगोपिजन्मेप्सुर्ब्रह्मेन्द्राद्यभिवन्दितः। गीतस्नुतिः सरित्पूरो नादनर्तितबर्हिणः। रागपल्लवितस्थानुर्गीतानमितपादपः। विस्मारिततृणग्रासमृगो मृगविलोभितः। व्याघ्रादिहिंस्रसहजवैरहर्ता सुगायनः। गाढोदीरितगोवृन्दप्रेमोत्कर्णितकर्णकः। निष्पन्दयान ब्रह्मादिवीक्षितो विश्ववन्दितः। शाखोत्कर्णशकुन्तौघश्छत्रायितबलाहकः। प्रसन्नः परमानन्दश्चित्रायितचराचरः। गोपिकामदनो गोपीकुचकुङ्कुममुद्रितः। गोपिकन्याजलक्रीडाहृष्टो गोप्यंशुकापृहत्। स्कन्धारोपितगोपस्रग्वासः कुन्दनिभस्मितः। गोपीनेत्रोत्पलशशी गोपिकायाचितांशुकः। गोपीनमस्कृयादेष्टा गोप्येककरवन्दितः। गोप्यञ्जलिविशेषार्थी गोपक्रीडाविलोभितः। शान्तवासस्फुरद्गोपीकृताञ्जलिरघापहः। गोपिकेलिविलासार्थी गोपीसम्पूर्णकामदः। गोपस्त्रीवस्त्रदो गोपीचित्तचोरः कुतूहली। वृन्दावनप्रियो गोपबन्धुर्यज्वान्नयाचित। यज्ञेशो यज्ञभावज्ञो यज्ञपत्न्यभिवाञ्छितः। मुनिपत्नीवितीर्णान्न तृप्तो मुनिवधूप्रियः। द्विजपत्न्यभिभावज्ञो द्विजपत्नीवरप्रदः। प्रतिरुद्धः सती मोक्षप्रदो द्विजविमोहिता। मुनिज्ञानप्रदो यज्वस्तुतो वासवयागवित्। पितृप्रोक्तक्रियारूपः शक्रयागनिवारणः। शक्रामर्शकरः शक्रवृष्टिप्रशमनोन्मुखः। गोवर्धनधरो गोपगोवृन्दत्राणतत्परः। गोवर्धनगिरिच्छत्रचण्डदण्डभुजार्गलः। सप्ताहविधृताद्रीन्द्रो मेघवाहनगर्वहा। भुजाग्रोपरिविन्यस्तक्ष्माधरक्ष्माभृदच्युतः। स्वस्थानस्थापितगिरिर्गोपीध्यक्षतार्चितः। सुमनः सुमनो वृष्टिहृष्टो वासववन्दितः। कामधेनुपयः पूराभिषिक्तः सुरभिस्तुतः। धरां घ्रीरोषधीरो मा धर्मगोप्ता मनोमयः। ज्ञानयज्ञप्रियः शास्त्रनेत्रः सर्वार्थसारथिः। ऐरावतकरानीतवियद्गङ्गाप्लुतो विभुः। ब्रह्माभिषिक्तो गोगोप्ता सर्वलोकशुभङ्करः। सर्ववेदमयो मग्ननन्दान्वेषि पितृप्रियः। वरुणोदीरितात्मेक्षा कौतुको वरुणार्चितः। वरुणानीतजनको गोपज्ञातात्मवैभवः। स्वर्लोकालोकसंहृष्टगोपवर्गत्रिवर्गदः। ब्रह्महृद्गोपितो गोपदृष्टा ब्रह्मपदप्रदः। शरच्चन्द्रविहारोत्कः श्रीपतिर्वशकोक्षमः। भयापहो भर्तृरुद्धः गोपिकाध्यानगोचरः। गोपिकानयनास्वाद्यो गोपिनर्मुक्तिनिर्वृतः। गोपिकामानहरणो गोपिकाशतयूथपः। वैजयन्तीस्रगाकल्पो गोपिकामानवर्धनः। गोपकान्तासुनिर्देष्टा कान्तो मन्मथमन्मथः। स्वात्मास्य दत्तताम्बूलः फलितोत्कृष्टयौवनः। वल्लवीस्तनसक्ताक्षो वल्लवी प्रेमचालितः। गोपीचेलाञ्चलासीनो गोपीनेत्राब्जषट्पदः। रासक्रीडासमासक्तो गोपीमण्डलमण्डनः। गोपीहेममणिश्रेणिमध्येन्द्रमणिरुज्ज्वलः। विद्याधरेन्दुशापघ्नः शङ्खचूडशिरोहरः। शङ्खचूडशिरोरत्नसम्प्रीणितबलो नगः। अरिष्टारिष्टकृद्दुष्टकेशिदैत्यनिषूदनः। सरसः सस्मितमुखः सुस्थिरो विरहाकुलः। सङ्कर्षणार्पितप्रीतिरक्रूरध्यानगोचरः। अक्रूरसंस्तुतो गूढो गुणवृत्त्युपलक्षितः। प्रमाणगम्यस्तन्मात्रावयवी बुद्धितत्परः। सर्वप्रमाणप्रमधिः सर्वप्रत्ययसाधकः। पुरुषश्च प्रधानात्मा विपर्यासविलोचनः। मधुराजनसंवीक्ष्यो रजकप्रतिघातकः। विचित्राम्बरसंवीतो मालाकारवरप्रदः। कुब्जावक्रत्वनिर्मोक्ता कुब्जायौवनदायकः। कुब्जाङ्गरागसुरभिः कंसकोदण्डखण्डनः। धीरः कुवलयापीडमर्दनः कंसभीतिकृत्। दन्तिदन्तायुधोरङ्गत्रासको मल्लयुद्धवित्। चाणूरहन्ता कंसारिर्देवकी हर्षदायकः। वसुदेवपदानम्रः पितृबन्धविमोचनः। ऊर्वीभयापहो भूप उग्रसेनाधिपत्यदः। आद्यास्थितशचीनाथः सुधर्मानयनक्षमः। आद्यो द्विजातिसत्कर्ता शिष्टाचारप्रदर्शकः। सान्दीपनिकृताभ्यस्तविद्याभ्यासैकधीः सुधीः। गर्वभीष्टक्रियादक्षः पश्चिमोदधिपूजितः। हतपञ्चजनप्राप्तपाञ्चजन्योऽयमार्चितः। धर्मराजजयानीतगुरुपुत्र उरुक्रमः। गुरुपुत्रप्रदशास्ता मधुराजसभासदः। जामदग्न्यसमभ्यर्चो गोमन्तगिरिसञ्चरः। गोमन्तदावशमनो गरुडानीतभूषणः। चक्राद्यायुधसंशोभी जरासन्धमदापहः। शृगालावनिपालघ्नः शृगालात्मजराज्यदः। विध्वस्तकालयवनो मुचुकुन्दवरप्रदः। अज्ञापितमहाम्भोधिर्द्वारकापुरकल्पनः। द्वारकानिलयो रुक्मिमानहन्ता यदुद्वहः। रुचिरो रुक्मिणीजानिः प्रद्युम्नजनकः प्रभुः। अपाकृतत्रिलोकार्तिरनिरुद्धपितामहः। अनिरुद्धपदान्वेषी चक्री गरुडवाहनः। बाणासुरपुरीरोधा रक्षाज्वलनयन्त्रजित्। धूतप्रमथसंरम्भोजितमाहेश्वरज्वरः। षट्चक्रशक्तिनिर्जेता भूतवेतालमोहकृत्। शम्भुत्रिशूलजिच्छम्भुजृम्भनः शम्भुसंस्तुतः। इन्द्रियात्मेन्दुहृदयः सर्वयोगेश्वरेश्वरः। हिरण्यगर्भहृदयो मोहावर्तनिवर्तनः। आत्मज्ञाननिधिर्मेधा कोशस्तन्मात्ररूपवान्। इन्द्रोऽग्निवदनः कालनाभः सर्वागमाध्वगः। तुरीयः सर्वधीसाक्षी द्वन्द्वारामात्मदूरगः। अज्ञातपारोवश्य श्रीरव्याकृतविहारवान्। आत्मप्रदीपो विज्ञानमात्रात्मा श्रीनिकेतनः। बाणबाहुवनच्छेत्ता महेन्द्रप्रीतिवर्धनः। अनिरुद्धनिरोधज्ञो जलेशाहृतगोकुलः। जलेशविजयी वीरः सत्राजिद्रत्नयाचकः। प्रसेन्नान्वेषणोद्युक्तो जाम्बवद्धृतरत्नदः। जितर्क्षराजतनया हर्ता जाम्बवती प्रियः। सत्यभामा प्रियः कामः शतधन्वशिरोहरः। कालिन्दीपतिरक्रूरबन्धुरक्रूररत्नदः। कैकेयी रमणो भद्रा भर्ता नाग्नजितीधवः। माद्री मनोहरः शैब्या प्राणबन्धुरुरुक्रमः। सुशीलादयितो मित्रविन्दा नेत्रमहोत्सवः। लक्ष्मणावल्लभो रुद्धप्राग्ज्योतिषमहापुरः। सुरपाशावृतिच्छेदी मुरारिक्रूरयुद्धवित्। हयग्रीवशिरोहर्ता सर्वात्मा सर्वदर्शनः। नरकासुरविच्छेत्ता नरकात्मजराज्यदः। पृथ्वीस्तुतः प्रकाशात्मा हृद्यो यज्ञफलप्रदः। गुणग्राही गुणद्रष्टा गूढस्वात्मा विभूतिमान्। कविर्जगदुपद्रष्टा परमाक्षरविग्रहः। प्रपन्नपालनो माली महद्ब्रह्मविवर्धनः। वाच्यवाचकशक्त्यर्थः सर्वव्याकृतसिद्धिदः। स्वयं प्रभुरनिर्वेद्यः स्वप्रकाशश्चिरन्तनः। नादात्मा मन्त्रकोटीशो नानावादनिरोधकः। कन्दर्पकोटिलावण्यः परार्थैकप्रयोजकः। अमरीकृतदेवौघः कन्यकाम्बधमोचनः। षोडशस्त्रीसहस्रेशः कान्तः कान्तामनुभवः। क्रीडारत्नाचलाहर्ता वरुणच्छत्रशोभितः। शक्राभिवन्दितः शक्रजननी कुण्डलप्रदः। अदितिप्रस्तुतस्तोत्रो ब्राह्मणोद्घुष्टचेतनः। पुराणः संयमी जन्मा लिप्तः षड्विंशकोऽर्थदः। यशस्य नीतिराद्यन्तरहितः सत्कथाप्रियः। ब्रह्मबोधः परानन्दपारिजातापहारकः। पौण्ड्रकप्राणहरणः काशीराजनिषूदनः। कृत्यागर्वप्रशमनो विचक्रवधदीक्षितः। कंसविध्वंसनः साम्बजनको डिम्भकार्दनः। मुनिर्गोप्ता पितृवरप्रदः सवनदीक्षितः। रथी सारथ्यनिर्देष्टा फाल्गुनः फाल्गुनिप्रियः। सप्ताब्धिः सप्तनोद्भातो हरिः सप्ताब्धिभेदनः। आत्मप्रकाशः पूर्णश्रीरादिनारायणेक्षितः। विप्रपुत्रप्रदश्चैव सर्वमात्रसुतप्रदः। पार्थविस्मयकृत्पार्थप्रणवार्थप्रबोधनः। कैलासयात्रा सुमुखो बदर्याश्रमभूषणः। घण्टाकर्णक्रियामौढ्यात्तोषितो भक्तवत्सलः। मुनिवृन्दादिभिर्ध्येयो घण्टाकर्णवरप्रदः। तपश्चर्यापरश्चीरवासाः पिङ्गजटाधरः। प्रत्यक्षीकृतभूतेशः शिवस्तोता शिवस्तुतः। कृष्णा स्वयंवरालोककौतुकी सर्वसम्मतः। बलसंरम्भशमनो बलदर्शितपाण्डवः। यतिवेशार्जुनाभीष्टदायी सर्वात्मगोचरः। सुभद्रा फाल्गुनोद्वाहकर्ता प्रीणितफाल्गुनः। खाण्डवप्रीणितार्चिष्मान्मयदानवमोचनः। सुलभो राजसूयार्ह युधिष्ठिरनियोजकः। भीमार्दितजरासन्धो मागधात्मजराज्यदः। राजबन्धननिर्मुक्ता राजसूयाग्रपूजनः। चैद्याद्यसहनो भीष्मस्तुतः सात्वतपूर्वजः। सर्वात्मार्थसमाहर्ता मन्दारचलधारकः। यज्ञावतारः प्रह्लाद प्रतिज्ञा प्रतिपालकः। बलियज्ञसभाध्वंसी दृप्तक्षत्रकुलान्तकः। दशग्रीवान्तको जेता रेवती प्रेमवल्लभः। सर्वावताराधिष्ठाता वेदबाह्यविमोहनः। कलिदोषनिराकर्ता दशनामा दृढव्रतः। अमेयात्मा जगत्स्वामी वाग्मी चैद्यशिरोहरः। द्रौपदी रचितस्तोत्रः केशवः पुरुषोत्तमः। नारायणो मधुपतिर्माधवो दोषवर्जितः। गोविन्दः पुण्डरीकाक्षो विष्णुश्च मधुसूदनः। त्रिविक्रमस्त्रिलोकेशो वामनः श्रीधरः पुमान्। ऋषिकेशो वासुदेवः पद्मनाभो महाहृदः। दामोदरश्चतुर्व्यूहः पाञ्चालीमानरक्षणः। साल्वग्नः समरश्लाघी दन्तवक्त्रनिबर्हणः। दामोदरप्रियसखा पृथुका स्वादनप्रियः। घृणी दामोदरश्रीदो गोपी पुनरवेक्षकः। गोपिका मुक्तिदो योगी दुर्वासस्तृप्तिकारकः। अविज्ञातव्रजाकीर्णः पाण्डवालोकनो जयी। पार्थसारथ्यनिरतः प्राज्ञः पाण्डवदूत्यकृत्। विदुरातिथ्यसन्तुष्टः कुन्ती सन्तोषदायकः। सुयोधनतिरस्कर्ता दुर्योधनविकारवित्। विदुराभिष्ठुतो नित्यो वार्ष्णेयो मङ्गलात्मकः। पञ्चविंशतितत्त्वेशश्चतुर्विंशतिदेहभाक्। सर्वानुग्राहकः सर्वदाशार्ह सततार्चितः। अचिन्त्यो मधुरालापः साधुदर्शी दुरासदः। मनुष्यधर्मानुगतः कौरवेन्द्रक्षयेक्षिता। उपेन्द्रो दानवारातिरुरुगीतो महाद्युतिः। ब्रह्मण्यदेव श्रुतिमान् गोब्राह्मणहिताशयः। वरशीलः शिवारम्भः सुविज्ञानविमूर्तिमान्। स्वभावशुद्धः सन्मित्रः सुशरण्यः सुलक्षणः। धृतराष्ट्रगतो दृष्टिप्रदः कर्णविभेदनः। प्रतोदधृग्विश्वरूपविस्मारितधनञ्जयः। सामगानप्रियो धर्मधेनुर्वर्णोत्तमो व्ययः। चतुर्युगक्रियाकर्ता विश्वरूपप्रदर्शकः। ब्रह्मबोधपरित्रात पार्थो भीष्मार्थचक्रभृत्। अर्जुनायासविध्वंसी कालदंष्ट्राविभूषणः। सुजातानन्तमहिमा स्वप्नव्यापारितार्जुनः। अकालसन्ध्याघटनश्चक्रान्तरितभास्करः। दुष्टप्रमथनः पार्थप्रतिज्ञापरिपालकः। सिन्धुराजशिरः पातस्थानवक्ता विवेकदृक्। सुभद्राशोकहरणो द्रोणोत्सेकादिविस्मितः। पार्थमन्यूनिराकर्ता पाण्डवोत्सवदायकः। अङ्गुष्ठाक्रान्तकौन्तेयरथः शक्तो हि शीर्षजित्। कालकोपप्रशमनो भीमसेन जयप्रदः। अश्वत्थामवधायासत्रात पाण्डुसुतः कृती। इशिकास्त्रप्रशमनो द्रौणिरक्षाविचारणः। पार्थापहारितद्रौणिचूडामणिरभङ्गुरः। धृतराष्ट्रपरामृष्टभीमप्रतिकृतिस्मयः। भीष्मबुद्धिप्रदः शान्तः शरच्चन्द्रनिभाननः। गदाग्रजन्मा पाञ्चाली प्रतिज्ञापरिपालकः। गान्धारीकोपदृग्गुप्तधर्मसूनुरनामयः। प्रपन्नार्तिभयच्छेत्ता भीष्मशल्यव्यधावहः। शान्तः शान्तनवोदीर्णसर्वधर्मसमाहितः। स्मारितः ब्रह्मविद्यार्थप्रीतपार्थो महास्त्रवित्। प्रसादपरमोदारो गाङ्गेयसुगतिप्रदः। विपक्षपक्षक्षयकृत्परीक्षित्प्राणरक्षणः। जगद्गुरुर्धर्मसूनोर्वाजिमेधप्रवर्तकः। विहितार्थाप्तसत्कारो मासकात्परिवर्तदः। उत्तङ्कहर्षदात्मीयदिव्यरूपप्रदर्शकः। जनकावगतस्वोक्तभारतः सर्वभावनः। असोढयादवोद्रेको विहिताप्तादिपूजनः। समुद्रस्थापिताश्चर्यमुसलो वृष्णिवाहकः। मुनीशापायुधः पद्मासनादित्रिदशार्थितः। वृष्टिप्रत्यवहारोत्कस्वधामगमनोत्सुकः। प्रभासालोकनोद्युक्तो नानाविधनिमित्तकृत्। सर्वयादवसंसेव्यः सर्वोत्कृष्टपरिच्छदः। वेलाकाननसञ्चारी वेलानिलहृतश्रमः। कालात्मा यादवोऽनन्तस्तुतिः सन्तुष्टमानसः। द्विजालोकनसन्तुष्टः पुण्यतीर्थमहोत्सवः। सत्काराह्लादिताशेषभूसुरः सुरवल्लभः। पुण्यतीर्थाप्लुतः पुण्यः पुण्यदस्तीर्थपावनः। विप्रसात्कृतगोकोटिः शतकोटिः सुवर्णदः। स्वमायामोहिताशेषवृष्णिवीरो विशेषवित्। जलजायुधनिर्देष्टा स्वात्मा वेशितयादवः। देवताभीष्टवरदः कृतकृत्यः प्रसन्नधीः। स्थिरशेषायुतबलः सहस्रफणिवीक्षणः। ब्रह्मवृक्षवरच्छायासीनः पद्मासनस्थितः। प्रत्यगात्मा स्वभावार्थप्रणिधानपरायणः। व्याधेषु विद्धपूज्याङ्घ्रिर्निषादभयमोचनः। पुलिन्दस्तुतिसन्तुष्टः पुलिन्दसुगतिप्रदः। दारुकार्पितपार्थादिकरणीयोक्तिरीषिता। दिव्यदुन्दुभिसंयुक्तः पुष्पवृष्टिप्रपूजितः। पुराणः परमेशानः पूर्णभूमा परिष्टुतः। पतिराद्यः परं ब्रह्म परमात्मा परात्परः। इदं सहस्रं कृष्णस्य नाम्नां सर्वार्थदायकम्। अनन्तरूपी भगवान् व्याख्यातादौ स्वयंभुवे। तेन प्रोक्तं वसिष्ठाय ततो लब्ध्वा पराशरः। व्यासाय तेन सम्प्रोक्तं शुको व्यासादवाप्तवान्। तच्छिष्यैर्बहुभिर्भूमौ ख्यापितं द्वापरे युगे। कृष्णाज्ञया हरिहरः कलौ प्रख्यापयद्विभुः। इदं पठति भक्त्या यः शृणोति च समाहितः। स्वसिद्ध्यै प्रार्थयन्त्येनं तीर्थक्षेत्रादिदेवताः। प्रायश्चित्तान्यशेषाणि नालं यानि व्यपोहितुं। तानि पापानि नश्यन्ति सकृदस्य प्रशंसनात्। ऋणत्रयविमुक्तस्य श्रौतस्मार्तानुवर्तिनः। ऋषेस्त्रिमूर्तिरूपस्य फलं विन्देदिदं पठन्। इदं नाम सहस्रं यः पठत्येतच्छृणोति च। शिवलिङ्गसहस्रस्य स प्रतिष्ठाफलं लभेत्। इदं किरीटी सञ्जप्य जयी पाशुपतास्त्रभाक्। कृष्णस्य प्राणभूतः सन् कृष्णं सारथिमाप्तवान्। द्रौपद्या दमयन्त्या च सावित्र्या च सुशीलया। दुरितानि जितान्येतज्जपादाप्तं च वाञ्छितम्। किमिदं बहुना शंसन्मानवो मोदनिर्भरः। ब्रह्मानन्दमवाप्यान्ते कृष्णसायुज्यमाप्नुयात्। इति श्रीकृष्णसहस्रनामस्तोत्रं सम्पूर्णम्।